आसन्नपगाइवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिरुजूयतां देवानाग्निरतिरधीरो निवर्ततां देवानाग्निशक्यामुपासे विमादयं देवाना आयुः व्यतिरन्तु जीवसे तां पूर्वयानि विदाहुमहे वायानुचरमदितिमत्यमाश्रितम् आर्यमानो यथा वेदसामवृद्धे रक्षिता पायुरध्वस्तै स्वस्ति न इंद्र। हरि बोल हरि बोल हरि हरि बोल हरि। भदरं कर्णे शृणुयाम देव भदरं पश्येम जगत्राः स्थिरैरङ्गैः सुष्ठुवाग् स्वस्तनोर्भिः व्यसीमहि देवहितं ददायुः तदमिन्नो शरदो अन्ति देवाजतरान् सकराजरसन्तनो नाम पुत्रासो।